ராதே கிருஷ்ணா. ஓம் ஸ்ரீ மகாபெரிவா சரணம். நமஸ்காரம். நாராயணியம்ல இப்போ 71வது தசகத்திலேருந்து படிக்கலான் இருக்கேன். ஓம் ஸ்ரீ ஹரே நமஹ. யத்னேஷு சர்வேஷ்வபி நாவகேஷி கேஷி சபோஜேசி துரிஷ்டபந்துः त्वं सिन्धुजावाप्यैतीव मत्वा सम्प्राप्तवान् सिन्धुजवाजिरूपः गन्धर्वतामेष गतोऽपि रुक्षैः नाथैः समुद्वेचितसर्वलोकः भवद्विलोकावधिकोपवाटीं प्रमध्य पापः पुनरापतत्वां ताक्षार्पिताङ्घ्रेस्तव ताक्षयेशः चिक्षेपवक्षो भुवि नाम पादं भृगोपदाघातकथां निशम्य स्वेनापि शक्यं ततितीव मोहात् प्रपञ्चयन्नस्य कुराञ्जलं द्राक् अमुं च चिक्षोपित दूरदूरं सम्मूर्छितोऽपि हतिमूर्छितेन क्रोधोष्मणा खादितुमादृतस्वाम् त्वं वाहदण्डे कृतदीचवाः दण्डं न्यधास्तस्य मुखे तदानीं तद्वृद्धिरुद्धश्वसनो गतासुः सूक्तिभवन्नप्यममैक्यमागात् आलम्बमात्रेण पशुसुराणां प्रासादके नूत्नैवाश्वमेधे कृते त्वया हर्षवशात् सुरेन्द्राः त्वां तुष्टुवुः केशवनामधेयम् कंसाय ते शौरिसुतस्वमुक्त्वा तं तद्वदुःखं प्रतिरुध्य वाचां प्राप्तेन केशिक्षपणावसाने श्रीनारतेन त्वमभिष्टुतो भूः कदापि गोपैः सह काननान्ते निलायन क्रीडनलोलुपं त्वां मयात्मज प्राप दुरन्तमायो व्योमोऽभिधो व्योमचरोपरोधी सचोरपालायितवल्लवेषु चोरायितो गोपशिशून् पशून् च गुहासु कृत्वा भितधेशिलाभिः त्वया च भूत्वा परिवर्तितोऽभूत् एवं विधैः चादद्भुतकेलिभेदैः आनन्दमूर्छामतुलाम्रजस्य पदे पदे नूतनयन्नसीमं परात्मरूपिन् पवनेशपायाः. ஓம் ஸ்ரீ ஹரயே நமஹ. தசகம் 72. कंसोत्तनारदगिरा व्रजवासिनं त्वाम् आकर्ण्य दीर्णहृदय सहि गान्धिनेयम् आहूय कार्मुकमकच्चलतो भवन्तम् आनेतुमेन महिनो दहिनाथ शायिन् अक्रूरयेष भवदङ्घ्रि परशिराय द्वद्दर्शनाक्षममनाक्षितिपालभीत्यां तस्यान्ययैव पुनरीक्षितुमुत्य तत्स्वाम् आनन्दभारमतिभूरितरं पपार सोऽयं रथेन सुकृती भवतो निवासं गच्छन्मनोरथगणां स्वैदार्यमानान् आस्वादयन् मुहुरपाय भयेन दैवं सम्प्रार्थयन् पतिन किञ्चिदपि व्यजानात् द्रक्ष्यामि वेदशतगीतगतिं पुमांसं स्प्रक्ष्यामि किं स्विदपि नाम परिष्वजेयं किं वक्ष्यते स खलु मां क्वनु वीक्षितः स्याद् इत्थं निनाय स भवन्मयमेव मार्गम् भूयक्रमादभिविशन् भवदङ्घ्रिपूतं वृन्दावनं हरविरिञ्च सुराभिवन्द्यम् आनन्दमग्नैव लग्नैव प्रमोहे किं किं दशान्तरमवापनपङ्कजाक्ष पश्यन्नवन्तत भवद्विहृतिस्थलानि पांसुष्ववेष्टत भवच्चरणाङ्कितेषु किं ब्रूमहे बहुजना हि तदापि जाताः
एवं तु भक्तितरला विरलाः परात्मन् सायं स गोपभवनानि भवच्चरित्र गीतामृतप्रसृतकर्णरसायनानि पश्यन् प्रमोदसरितेव किलोह्यमानो गच्छन् भवद्भवनसन्निधिमन्वयासीत् तावद्ददर्श पशुदोहविलोकलोलो भक्तोत्तमागतिमिव प्रतिपालयन्तं भूमन्भवन्तमयमग्रजवन्तमन्तः ब्रह्मानुभूतिरससिन्धुमिवोत्वमन्तम् सायन्तनाप्लवविशेषविविक्तगात्रौ द्वौ पीतनीलरुचिराम्बरलोभनीयौ नातिप्रपञ्च धृतभूषणचारुवेशौ मन्दस्मिताग्रवदनौ स युवां ददर्श दूराद्रत्तात् समवहृह्य नमन्तमेनौ मुत्ताप्य भक्तकुलमौलिमतोपगूहन् हर्षान्विताक्षरगिरा कुशलानुयोगी पाणिं प्रगृह्य सबलोत्तगृहं निनेय नन्देन साकममितादरमर्चयित्वा तं यादवं तदुदितां निशमय्यवातां गोपेषु भूपतिनिदेशकथां निवेद्य नानाकथाभिरिहतेन निशामणैषीः चन्द्रागृहे किमुतचन्द्रभगागृहेनु राधागृहेनु भवने किमु मैत्रविन्दे दूतो विलम्बत इति प्रमदाभिरुच्चैः आशङ्कितो निशिमरुत्पुरनाथपायाः। ओं श्रीहरये नमः। दशकं 73। निशमय्यतवातयानवाता वृषमाथा पशुपालबालिकास्ताः किमिदं कथन्वितीमाः समवेता परिदेवितान्यकुर्वन् करुणानिधिरेष नन्दसूनुः कथमस्मान् विसृजेत् अनन्यनाथाः वतनः किमु दैवमेवमासीत् इति तास्वद्गतमानसा विलेपुः चरमप्रहरे प्रतिष्ठमानः सह पित्रा निजमित्रमण्डलैश्च परितापभरं नितम्बिनीनां शमयिष्यन् व्यमुचः सखायमेकम् अचिरादुपयामि सन्निधिं वो भविता साधुमयैव सङ्गमश्रीः अमृताम्बुनिधौ निमज्जयिष्ये धृतमित्याश्वसितावधूरकार्षीः सविषादभरं सयाञ्चमुच्चैः अतिदूरं वनिताभिरीक्ष्यमाणः मृदु तद्दिशि पातयन्नपाङ्गान् सबलो क्रूररथेन निर्गतो भूः अनसा बहुलेन वल्लभानां मनसा चानुगतोत्तवल्लभानां वनमातं मृगं विषण्णवृक्षं समतीतो यमुनातटीमयासीः नियमाय निमज्य वारिणि त्वाम् अभिवीक्ष्यातरतेऽपि गान्धिनेयः विवशो जनि किं विदं विभोस्ते ननु चित्रं त्ववलोकनं समन्तात् पुनरेष निमज्य पुण्यशाली पुरुषं त्वां परमं भुजङ्गभोगे अरिकम्बुगदाम्बुजैः स्फुरन्तं सुरसिद्धौ गपरीतमालुलोके स तदा परमात्मसौख्यसिन्धौ विनिमग्नप्रणुवन् प्रकारभेदैः अविलोक्य पुनश्च हर्षसिन्धोः अनुवृत्त्या पुलकावृतो ययौ त्वां
किमु शीतलिमा महाञ्जले यद् पुलकोसाविति चोदितेन तेन अतिहर्षनिरुत्तरेण साधौ रथवासी पवनेश पाहि मां त्वम्। ഓം ശ്രീ ഹരയേ നമഃ. ദശകം 74. സംപ്രാപ്തോ മഥുരാം ദിനാഥവിഗമേ തത്രാന്തരസ്മിൻ വസൻ ആരാമേ വിഹിതാശനഃ സഖിജനൈഃ യാഥഃ പുരീമീക്ഷിതും പ്രാപോ രാജപഥം ശിരശ്രുതിധൃത व्यालोककौतूहल स्त्रीपुंसोद्यतगण्यपुण्यनिगलैः आकृष्यमाणोऽनु किम् त्वत्पादद्युतिवत्सरागसुभगाः त्वन्मूर्तिवत्योषितः सम्प्राप्ता विलसत्पयोधररुचो लोलाभवद्दृष्टिवत् हारिण्यस्वधुरस्थलीवदयिते मन्दस्मितप्रौढिव नैर्मल्योल्लसिता कचौघरुचिवत् राजत्कलापाश्रिताः तासामाकलयन्नपाङ्गवलनैः मोदं प्रहर्षाद्भुत व्यालोलेषु जनेषु तत्र रजकौ कञ्चित्पटीं प्रार्थयन् कस्ते दास्यति राजकीयवसनौ याहीति तेनोदितः सत्यस्तस्य करेण शीशमघृताः सोऽप्यापपुण्यां गतिम् भूयो वायकमेकमायतमतिं तोषेण वेषोचितं ताश्वांसं स्वपदं निनेत सुकृतं को वेद जीवात्मनां मालाभिस्तबघैस्तवै अपि पुनः मालाकृता मानितो भक्तिं तेन वृतां दितेशितपरां लक्ष्मीं च लक्ष्मीपते कुब्जामब्जविलोचनां पति पुनः दृष्ट्वाङ्गरागे तया दत्ते साधु किलाङ्गरागमदताः तस्या महान्तं हृदि चित्तस्तां ऋजुतामतः प्रतयितुं गात्रेऽपि तस्या स्फुटं गृह्णन्मञ्जुकरेण तामुतनयः तावज्जगत्सुन्दरी तावन्निश्चितवैभवास्तव विभो नात्यन्तपापा जनाः यत्किञ्चिदत्तते स्म शक्त्यनुगुणं ताम्बूलमाल्यादिकं गृह्णान् कुसुमाति किञ्चन तदा मार्गे निबद्धाञ्जलिः आतिष्ठं बतः यतोऽद्य विपुलाम् आर्तिं व्रजामि प्रभो येष्यामीति विमुक्तयापि भगवन् आलेबदात्यातया दूरात् कातरया निरीक्षतशतिः त्वं प्राविशो गोपुरम् आघोषानुमितत्वदागममः हर्षोल्लसद्देवकी वक्षोजप्रगलत्पयोरसमिषात् त्वत्कीर्ति अन्तर्गता आविष्टो नगरी महोत्सववतीं कोदण्डशालां व्रजन् माधुर्येण नु तेजसानुपुरुषैः दूरेण दत्तान्तरः शग्भिर्भूषितमर्षितं वरधनुर्मामेति वातात् पुरः प्रगृह्णा समरोपय किल समाक् प्राङ्क्षीरभाङ्क्षीरपि श्वकंसक्षवनोत्सवस्य पुरतः प्रारम्भतूर्योपमः चाभत्वं समहाध्वनिस्तव विभो देवानरो माञ्चयत्
कंसस्यापि च वेपतुस्तदुदितः कोदण्डकण्ठद्वयी चण्डाभ्याहत रक्षिपूरुषरवैः उत्कूलितो भूत्वया शिष्टैर्दुष्टजनैः च दृष्टमहिमां प्रीत्या च भीत्या ततः सम्पश्यन् पुरसम्पदं प्रविचरन् सायं गतो वाटिकां श्रीदाम्ना सह राधिका विरहजं खेदं वदन् प्रस्वपन् आनन्दन् अवतार कार्यघटनात् वातेश संरक्ष माम्। ॐ श्रीहरये नमः। दशकं 75। प्रातः सन्त्रस्तभोज क्षितिपतिवचसा प्रस्तुते मल्लतूर्ये सङ्घे राण्यां च मञ्जान् अभिययुषि गते नन्दगोपेऽपि हर्म्यौ कंसे सौधाधिरूढे त्वमपि सह बलः सानुहच्चारुवेषो रङ्गद्वारं गतो भूः कुपितकुवलया पीडनागावलीढौ पापिष्ठापेहि मार्गा धृतमिति वचसा निष्ठुरक्रुद्धबुद्धेः अम्बष्टस्य प्रणोतात् अधिकजवजुषा हस्तिना गृह्यमाणः केलिमुक्तोत गोपी कुचकलशचिरस्पर्धिनौ कुम्भमस्य व्याहत्यालीयता स्मो चरणभुवि पुनः निर्गतो वल्गुहासी हस्तप्राप्योऽप्यगम्यो झटिति मुनिजनः एव धावन् गजेन्द्रं क्रीडन्नापात्य भूमौ पुनरभिपततः तस्य दन्तं सजीवौ मूलादुन्मूल्य तन्मूलकमहितमहा मौक्तिकान्यात्ममित्रे प्रादास्पंहारमेभिः ललितविरचितं राधिकायै दिशेति गृह्णानं दन्तमंसेयुतमतहलिना रङ्गमङ्गाविशन्तं त्वामङ्गल्याङ्गभङ्गीरभसहृतमनो लोचना वीक्ष्य लोकाः हं हो धन्योऽनुनन्दो नहि पशुपालाङ्गना नो यशोदा नो धन्ये क्षणा स्म श्रीजगति वयमेवेति सर्वे शशंसुः पूर्णं ब्रह्मैव साक्षात् निरवधि परमानन्द सान्द्रप्रकाशं गोपेषु त्वं व्यलासीः न खलु बहुजनैः तावदा वेदितो भूः दृष्ट्वा तत्त्वां तदेदं प्रथममुपगते पुण्यकाले जनौघाः पूर्णानन्दाविपापाः सरसमभिजगुः त्वत्कृतानि स्मृतानि चाणूरो मल्लवीरस्तदनुनिबगिरा मुष्टिको मुष्टिशाली त्वां रामं चाभिपेदे चटचटिति मिथो मुष्टिपातातिरुक्षम् उत्पातापातनाकर्षण विविधरणान् यासतां तत्र चित्रं मृत्यो प्रागेव मल्ल प्रभुरगमदयं भूरिशो बन्धमोक्षान् हाधिकष्टं कुमारौ सुललितवपुषौ मल्लवीरौ कठोरौ
न द्रक्ष्यामो व्रजामः त्वरितमिति जने भाषमाणे तदानीं चाणूरं तं करोर्भ्रमाण विगलदसु पोतयामासिथोर्व्यां पिष्ठो भूर्मुष्टिकोऽपि धृतमतः हलिना नष्टशिष्टै दधावे कंसः संवार्य तूर्यं खलमतिरविदन् कार्यमार्यान् पितॄंस्तान् आहन्तुं व्याप्तमूर्तेः तव च समशिषद् दूरमुत्सरणाय रुष्टो दुष्टोक्तिभिस्त्वं गरुडैव गिरिं मञ्चन्नुदञ्चत् खड्गव्यावल्गदुस्सङ्ग्रहमपि च हठात् प्राग्रहीरौग्रसेनिं सद्यो निष्टपिष्टसन्ध्युं भुवि नरपतिमापात्य तस्योपरिष्टात् त्वय्यापात्ये तदैव त्वदुपरि पतिता नाकिना पुष्पवृष्टिः किं ब्रूमस्तदानीं सततमभिभिया त्वद्गतात्मा सभेजे सायुज्यं त्वद्वधोत्ता परमपरमियं वासना कालनेमेः तद्भ्रातॄनष्टपिष्ट्वा धृतमतपितरो सन्नमौग्रसेनौ कृत्वा राजानमुच्चैः यदुकुलमखिलं मोदयन् कामदानैः भक्तानामुत्तमञ्चोद्धवममरगुरोः आप्तनीतिं सखायौ लब्ध्वा तुष्टो नगर्यां पवनपुरपते रुन्धि मे सर्वरोगान्। ओम श्री हरये நமः. 71லேருந்து 75 வரைக்கும் இப்போ நான் படிச்சிருக்கேன். ஓம் ஸ்ரீ குருவாயூரப்பா சரணம். ராதே கிருஷ்ணா. ஓம் ஸ்ரீ மகா பெரிவா சரணம். நமஸ்காரம்.